स्कन्दम् 1 अध्यायम् 6 अथ षष्ठोऽध्यायः सूतोवाच एवं निशम्य भगवान् देवर्षिर्जन्मकर्म च भूयः पप्रच्छ तं ब्रह्मन् व्यासः सत्यवतीसुतः व्यासोवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिस्तव वर्तमानो वयस्याध्ये ततः किम् अकरोत् भवान् स्वायम्भुवः कया वृत्त्या वर्तितं ते परं वयः कथं चेदम् उदस्राक्षीः काले प्राप्ते कळेवरं प्राक्कल्पविषयामेधां स्मृतिं ते सुरसत्तम न ह्येष व्यवधात् काल एष सर्वनिराकृतिः नारदोवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिर्मम वर्तमानो वयस्याध्ये तदेतत् अकारशम् एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजे अनन्यगतौ चक्रे स्नेहानुबन्धनं शाश्वतन्त्रा न कल्पासीद् योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषाधारुमयी यदा अहं च तद्ब्रह्मकुले ऊषिवान् तदपेक्षया दिग्देशकालाव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गदां गेहात् दुहन्तीं निशिगाम्पति सर्पोदशद्भदास्पृष्ट कृपणां कालचोदितः तदा तदहमीशस्य भक्तानां समभीप्सदः अनुग्रहं मन्यमानः प्रादिष्टं दिशमुत्तरां स्पीदान् जनपदान् तत्र पुरग्रामवृजाकरान् खेडकर्वडवाडी च वनान्युपवनानि च चित्रधातु विचित्राध्रीन् इव भग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनीसुरसेविताः चित्रस्वनैपत्ररथैर्विभ्रमद्भ्रमरश्रियः नळवेणुसरस्तम्भ कुशकीचकगह्वरम् एक एवादियादोहम् अद्राक्षं विपिनं महद घोरं प्रतिभयाकारं यालोलुकशिवाजिरं परिश्रान्तेन्द्रियात्माहं त्रिट्परीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मनुजे अरण्ये पिप्पलोबस्थ आस्थितः आत्मनात्मानम् आत्मस्थं यदाश्रुतम् अचिन्तयन् ध्यायदच्चरणाम्बोजं भावनिर्जितचेतसा औद्गण्ड्य अश्रुकलाक्षस्य कृत्यासीन्मेषणैर्हरिः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द प्रेमादिवरनिर्भिन्न पुलकाङ्गोदिनिर्वृतः आनन्दसम्प्लवेलीनो नापश्यमुभयं मुने रूपं भगवतो यत्तन् मनःखान्तं सुचापहम् अपश्यन् सगसोत्तस्ते वैक्लव्यादुर्मना इव दिग्दृष्टुस्तन् अहं भूयः प्रणिधाय मनोहृदे वीक्षमाणोऽपि नापश्यम् अविद्रुप्त इवादुरः एवं यदन्तं विजने मामाह गोचरो गिरां गम्भीरसक्षणया वाचा शुचप्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मां दृष्टुमिहार्हति अभिपक्वकषायाणां दुर्दर्शोऽहं कुयोगिनां सकृद्यद्दर्शितं रूपम् एतत्कामायते यनग मत्कामसनगै साधुः सर्वान् मुञ्जति हृच्छयान् सत्सेवया दीर्घया ते जाता मयि दृढामतिः हित्वा वद्यमिमं लोकं गन्धामज्जनतामसि मतिर्मयि निबध्येयं न विबध्येद करिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तपुरराम तन्महद्भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महदां महीयसे श्रीष्णावनामं विदधेनुकम्पितः नामानि अनन्तस्य हदत्र बप्पडन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यडन् तुष्टमनागतस्पृहः कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतेर्ब्रह्मन् असक्तस्यामलात्मनः कालप्रादुरभूत्काले तडित्सौदामनी यदा प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणो न्यपतत्पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्बसि उदन्मदः शिशैशोरनुप्राणं विविशेऽन्दरहं विभो सहस्रयुगपर्यन्ते उत्थायेदं शुश्रूषतः मरीचिमिश्रारुषेः
प्राणेभ्योऽहं च जग्निरे अन्तर्बहिश्च लोकान्त्रेन् पर्येमि स्कन्दितवृतः अनुग्रहान् महाविष्णोः अविगाधगतिक्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषितां मूर्छयित्वा हरिकथां गायमानच्छराम्यहं प्रगायतस्ववीर्याणि तीर्थपादप्रियश्रवाः आहूत इव मे शीघ्रं दर्शनं यादि चेतसि एतत्यादुरचित्तानां मात्रास्पर्शेच्छयामोः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपदैः कामलोभहतो मोहः मुकुन्दसेवया यद्वदे तदात्माद्दानसायदि सर्वं तदिदमाख्यातं यत्पृष्टोकं त्वया नग जन्मकर्मरहस्यं मे भवदच्च आत्मतोषणं सुतोवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणां रणयन् ययव्यादृच्छिको मुनिः अहो देवर्षिर्धन्योऽयं यत्कीर्तिं सार्ङ्गधन्वनः गायन्माद्यन्निदं तन्द्र्या रमयत्यादुरं जगदे श्रीहरये नमः।